सर्वेभ्यो नमस्कारः। पीताम्बरं करविराजितशङ्खचक्रकौमोदकी सरसिजं करुणासमुद्रं राधासहायमतिसुन्दरमन्दहासं वातालयेशमनिशं हृदि भावयामि। दशमः श्लोकः। जानन्नुपायमथ देहमजो विभज्य स्त्रीपुंसभावमभजन्मनु तद्वधूभ्यां ताभ्यां च मानुषकुलानि विवर्धयन्स्त्वं गोविन्दमारुतपुरेश निरुन्धिरोगान्। पदच्छेदः। जानन् उपायम् अथ देहम् अजः विभज्य स्त्रीपुंसभावम् अभजत् मनु तद्वधूभ्यां ताभ्यां च मानुषकुलानि विवर्धयन् त्वं गोविन्द मारुतपुरेश निरुन्धि रोगान्। अन्वयः। अथ उपायं जानन् अजः देहं विभज्य मनु तद्वधूभ्यां स्त्रीपुंसभावम् अभजत्। हे मारुतपुरेश गोविन्द, ताभ्यां च मानुषकुलानि विवर्धयन् त्वं मे रोगान् निरुन्धि। नवमे श्लोके विधिः भगवतः पदाम्बुजम् आश्रितोऽभूत् इति ज्ञातम्। अथ ध्यानफलम् आह। भगवत्पादकमलस्मरणस्य फलमाह। अथ भगवत्स्मरणानन्तरं भगवत्पदाम्बुजध्यानानुभावेन श्रीहरेः चरणारविन्दध्यानोत्तरकालम् अजः ब्रह्मदेवः उपायं जानन् सर्गवृद्धिकौशलं जानन् सृष्टये हेतुभूतं वृद्धिकौशलं जानन् अवगच्छन् भगवत्प्रसादात् उपायं ज्ञातवान् इति भावः। उपायज्ञः सन् देहं विभज्य स्वशरीरं विभज्य द्विधा विभागं कृत्वा सृष्टिवर्धने उपायं जानन् स्वदेहम् एकमर्धं मनुरूपेण अन्यदर्धं शतरूपास्वरूपेण विभज्य मनु तद्वधूभ्यां मनुश्च तद्वधूश्च ताभ्यां मनुः स्वायंभुव मनुः तद्वधूः तस्य वधूः शतरूपा ताभ्यां स्त्रीपुंसभावं स्त्री च पुमाञ्च स्त्रीपुंसौ तयोः स्त्रीपुंसयोः भावम् अभजत् आश्रितः अभूत् स्त्रीपुंसभावम् अवलम्बितवान् प्राप। भजसेवायाम् इत्यस्मात् लङ्लकारे परस्मैपदे प्रथमपुरुष एकवचनम् अभजत्। स्वशरीरार्धेन शतरूपाम् अन्यार्धेन मनुं च ससर्ज। अथ प्रकरणम् उपसंहरन् प्रार्थयते। हे मारुतपुरेश, हे पवनपुरेश गोविन्द, हे विष्णो, गाम् अर्थात् पृथिवीं धेनुं वेदमयीं वाणीं स्वर्गं वा विन्दतीति गोविन्दः। हे गोविन्द, अच्युतानन्त गोविन्द नामोच्चारण भेषजात् नश्यन्ति सकला रोगाः सत्यं सत्यं वदाम्यह इति व्यासोक्तिः आचार्यैः सूचिता। हे मारुतपुरेश, हे गोविन्द, ताभ्यां च तेन च तया च स्वायंभुवमनु शतरूपाभ्यां मानुषकुलानि विवर्धयन् मनुष्यवंशान् वर्धयन् मैथुनेन वर्धयन् ब्रह्मणः आदेशेन मैथुनधर्मेण प्रजासर्गे प्रवृत्ताभ्यां ताभ्यां मनु शतरूपाभ्यां भुवि मनुष्यकुलानि विवर्धयन् त्वं भगवान् विष्णुः मे मम अनन्यशरणस्य कवेः रोगान् बाह्यान् आभ्यन्तराश्च आमयान् निरुन्धि वारय। नीपूर्वकात् रुधिर् धातोः परस्मैपदे लोट्लकारे मध्यमपुरुष एकवचनं निरुन्धि मे रोगान् त्वं निरुन्धि। भागवते तृतीये स्कन्धे 12 अध्याये श्लोकः
ऋषीणां भूरिवीर्याणामपि सर्गमविस्तृतं ज्ञात्वा तद्हृदये भूयश्चिन्तयामास कौरव। भूरिवीर्याणामपि अधिकवीर्याणामपि ऋषीणां सर्गं सृष्टिकर्म अविस्तृतम् अधिकं न भवति इति ज्ञात्वा भूयः ब्रह्मदेवः हृदये चिन्तयामास। अहो अद्भुतमेतन्मे व्यापृतस्यापि नित्यदा न ह्येधन्ते प्रजा नूनं दैवमत्र विघातकम्। अहो अद्भुतम् अत्याश्चर्यं नित्यदा सदा व्यापृतस्य मे मम प्रजाः न हि एधन्ते न हि वर्धन्ते अत्र दैवं विघातकम्। एवं युक्तकृतस्तस्य दैवं च अवेक्षतस्तदा कस्य रूपमभूद्वेधा यत् कायमभिचक्षते। युक्तकृतः दैवम् अवेक्षतः तस्य कस्य ब्रह्मदेवस्य रूपं द्वेधा अभूत्। ताभ्यां रूपविभागाभ्यां मिथुनं स्त्री पुरुषश्च समपद्यत। तत्र पुमान् यः तु सः स्वराट् स्वयंभुवः मनुः अभूत्। स्त्री या आसीत् क्षतरूपाख्या महिष्यस्य महात्मनः तदा मिथुनधर्मेण प्रजा ह्येधां बभूविरे। या स्त्री शतरूपाख्या आसीत् महात्मनः अस्य महिषी तदा मिथुनधर्मेण स्त्रीपुरुष संयोगरूपधर्मेण प्रजाः हि बभूविरे इति भागवते। भगवतः विष्णोः चरणारविन्दध्यानोत्तरकालं भगवदनुग्रहेण सर्गवृद्धेः उपायम् अजानन् ब्रह्मा स्वयं मनुः शतरूपा इत्येवं स्त्रीपुंसभावं स्वीकुर्वन् स्वं शरीरं द्विधा व्यभजत्। ताभ्यां भगवान् विष्णुः मनुष्यवंशानां वृद्धिम् अकारयत् इति सारः। इति जगत्सृष्टिभेदवर्णनं दशमं दशकम्। जानन्नुपायमथ देहमजो विभज्य स्त्रीपुंसभावमभजन् मनु तद्वधूभ्यां ताभ्यां च मानुषकुलानि विवर्धयन्स्त्वं गोविन्दमारुतपुरेश निरुन्धिरोगान्। ॐ सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्ति शान्ति शान्तिः। हरिः ॐ श्रीगुरुभ्यो नमः। हरिः ॐ। धन्यवादः।